संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठों में हमने चतुर्थी विभक्ति के बारे में जानकारी प्राप्त की। इस पाठ में उसका स्मरण करेंगे और एक संदर्भ भी जानेंगे जिसमें चतुर्थी विभक्ति का प्रयोग होता है। नमस्कारः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। वयं पूर्वतन पाठे चतुर्थी विभक्तिं ज्ञातवन्तः। पुनस्मरणम् इदानीं कुर्मः। यथा बालकः गोविन्दाय वस्त्रं ददाति, बालिका महिलायै शाटिकां ददाति। एतादृशवाक्यानि वदन्ति वा? वदतु। रामः कृष्णाय फलं ददाति। रामः भीमाय पुस्तकं ददाति। उत्तमम्। गोपालः रामाय धनं ददाति। उत्तमम्। कृष्णः रामाय लेखनीं ददाति। माता पुत्राय फलं ददाति। रामः लक्ष्मणाय पुस्तकं ददाति। वैद्यः मह्यम् औषधं ददाति। अहं मित्राय मोदकं ददामि। सुरेशः गिरीशाय लेखनीं ददाति। रामः आपणिकाय धनं ददाति। अहं मित्राय दर्पणं ददामि। अहं मित्राय भोजनं ददामि। भक्ताः देवाय फलपुष्पाणि ददति। पिता पुत्राय कन्दुकं ददाति। अहं भिक्षुकाय वस्त्रं ददामि। माता पुत्राय क्षीरं ददाति। पिता पुत्र्यै वस्त्रं ददाति। अहं मित्राय पुस्तकं ददामि। पिता पुत्राय फलं ददाति। इदानीं चतुर्थी विभक्तेः बहुवचन रूपाणि भवेयुः। यथा शिक्षकः छात्रेभ्यः पत्रं ददाति, व्यवस्थापकः शिक्षिकाभ्यः उपायनं ददाति। एतादृशवाक्यानि वदामः। वदतु। सुहासः छात्रेभ्यः रोटिकां ददाति। उत्तमम्। बालकः छात्रेभ्यः पुस्तकं ददाति। माता पुत्रेभ्यः क्षीरं ददाति। बालकः दरिद्रेभ्यः आहारं ददाति। पुनः वदतु। बालकः दरिद्रेभ्यः आहारं ददाति। उत्तमम्। राजा भिक्षुकेभ्यः धनं ददाति। उत्तमम्। गोविन्दः जनेभ्यः वस्त्रं ददाति। उत्तमम्। गुरुः शिष्येभ्यः विद्यां ददाति। बालकः गजेभ्यः इक्षुदण्डं ददाति। वैद्यः रुग्णेभ्यः औषधं ददाति। पिता पुत्रेभ्यः पुस्तकानि ददाति। उत्तमम्। कुम्भकारः जनेभ्यः घटं ददाति। उत्तमम्। अहं मित्रेभ्यः मोदकान् ददामि। उत्तमम्। वयं भिक्षुकेभ्यः धनं दद्मः। उत्तमम्। सचिन तेंडुलकरः बालकेभ्यः विद्यां ददाति। उत्तमम्। पुनः वदतु। सचिन तेंडुलकरः अनाथबालकेभ्यः विद्यां ददाति। लता दरिद्रेभ्यः मधुरं ददाति। माता पुत्रेभ्यः कन्दुकं ददाति। पिता याचकेभ्यः भोजनं ददाति। अहं मित्रेभ्यः पुष्पं ददामि। रम्या सखीभ्यः वस्त्रं ददाति। इदानीम् अन्यविधम् अभ्यासं कुर्मः। एषः कन्दुकः। अहं कन्दुकं वेदव्रताय ददामि। अहं कन्दुकं वेदव्रताय ददामि। वेदव्रतः अन्यस्मै ददाति, परन्तु एकं वाक्यं वदति अनन्तरं ददाति। भवान् कस्मै ददाति? अहं कन्दुकं पवनाय ददामि। उत्तमम्। अहं कन्दुकं शाश्वताय ददामि। अहं कन्दुकं गिरिशाय ददामि।
प्रशान्ताय ददामि। अहम् आदित्याय ददामि। अहं सुधन्वाय ददामि। ಹಾ ಸುಧನ್ವನ್ ಸುಧನ್ವನೇ ದದಾಮಿ. ಪುನಃ ವದತು. अहं सुधन्वने ददामि। अहं पवनाय ददामि। अहं सुहासाय ददामि। अहं जगदीशाय ददामि। ಬಹು ಉತ್ತಮಂ. अहं दीपिकायै ददामि। अहं निकितायै ददामि। अहं निखिलायै ददामि। अहं नित्यायै ददामि। अहं नम्रतायै ददामि। अहं पार्वत्यै ददामि। अहं श्रुत्यै ददामि। अहं सहनायै ददामि। अहम् ऐश्वर्यायै ददामि। अहं कस्मै ददामि? भवती शिक्षकाय ददातु। अहं शिक्षकाय ददामि। ಧನ್ಯವಾದः. इदानीं चतुर्थी विभक्तेः विषये अन्यमेकं नूतनम् अंशं जानीमः. वेदव्रताय संगीतं रोचते, सहनायै पाठः रोचते. एवं रोचते इत्यस्य योगे चतुर्थी विभक्तिः भवति. वेदव्रतः वेदव्रताय, वेदव्रताय संगीतं रोचते, वेदव्रताय संगीतं रोचते, सहनायै रोटिका रोचते. एतादृशवाक्यानि वदन्तु. रोचते इत्यपि शब्दः भवेत् वाक्ये. वदन्ति वा? रमेशाय फलं रोचते। रामाय गीतं रोचते। गोपालाय कबड्डी क्रीडा रोचते। लतायै व्याकरणं रोचते। रमायै पुस्तकं रोचते। निखिलायै पुष्पं रोचते। इदानीम् एतादृशानि वाक्यानि बहूनि उक्त्वा अभ्यासं कुर्मः. अत्र रोचते इति क्रियापदम् अस्ति. रोचते इत्यस्य योगे का विभक्तिः भवति? चतुर्थी विभक्तिः भवति। बहु उत्तमं. रोचते कस्मै रोचते? बाबूलालाय रोचते. तर्हि पूर्णवाक्यं बाबूलालाय रोटिका रोचते. वदन्तु. बाबूलालाय रोटिका रोचते। सदानन्दाय मधुरं रोचते। राधेश्यामाय भाषणं रोचते। नन्दकिशोराय विहारः रोचते। कवये काव्यं रोचते। श्रीपतये वादः रोचते। ऋषये तपः रोचते। शिशवे फलं रोचते। भगिन्यै कार्यं रोचते। गौर्यै क्षीरं रोचते। दात्रे श्लाघनं रोचते। उषायै भ्रमणं रोचते। रोटिका कस्मै रोचते? रोटिका बाबूलालाय रोचते। उत्तमं. मधुरं कस्मै रोचते? मधुरं सदानन्दाय रोचते। उत्तमं. भाषणं कस्मै रोचते? भाषणं राधेश्यामाय रोचते। फलं कस्मै रोचते? फलं शिशवे रोचते। उत्तमं. क्षीरं कस्यै रोचते? क्षीरं गौर्यै रोचते। भ्रमणं कस्यै रोचते? भ्रमणम् उषायै रोचते। इदानीं भवत्सु कस्मै किं रोचते इति वाक्यानि वदन्तु. तथैव कस्मै किं न रोचते इत्यपि वाक्यानि वदन्तु. वदन्ति वा? पवनाय ऐस्क्रीम रोचते। ओ ऐस्क्रीम पयोहिमं. पवनाय पयोहिमं रोचते. उत्तमं. शाश्वताय चाक्लेहः रोचते। उत्तमं. लक्ष्मणाय मोदकं रोचते। रामाय आम्रफलं रोचते। मह्यम् अहिंसा न रोचते। ओ उत्तमम्. अहिंसा न रोचते. अध्यापकाय कोलाहलः न रोचते।
पवनाय फलं न रोचते सुहासाय कन्दुकक्रीडा रोचते जगदीशाय औषधं न रोचते सुहासाय कदलीफलं रोचते निकितायै चलचित्रं रोचते निखिलायै गणितं रोचते अध्यापकाय उत्तमछात्राः रोचन्ते उत्तमम् उत्तमछात्राः मह्यं रोचन्ते नम्रतायै रोटिका न रोचते पार्वत्यै नवनीतं न रोचते श्रुत्यै गानं रोचते रचनायै भूगोलं रोचते ऐश्वर्यायै पुष्पं रोचते मेघायै क्षीरं योजते रोचते मेघायै क्षीरं रोचते रोचते जब इसका प्रयोग करते हैं तब जिसको प्रिय होता है उस शब्द की चतुर्थी विभक्ति होती है। इदानीम् अन्यम् एकम् अभ्यासं कुर्मः। अत्र एकं चक्रम् अस्ति। चक्रे बहुविधाः शब्दाः सन्ति। मध्ये रोचते इति क्रियापदमस्ति। रोचते इत्यस्य योगे का विभक्तिः भवति? चतुर्थी विभक्तिः भवति। समीचीनं। रोचते इति अस्ति। व्याकरणं रोचते। व्याकरणं कस्मै रोचते? व्याकरणं जनार्दनाय रोचते। एवं रोचते इति यदा भवति तदा जनार्दनाय व्याकरणं रोचते। वदन्तु। जनार्दनाय व्याकरणं रोचते। उत्तमम्। अरविन्दाय क्रीडा रोचते। उत्तमम्। लतायै पठनं रोचते। भगिन्यै नृत्यं रोचते। वाण्यै आभरणं रोचते। मित्राय नाटकं रोचते। मित्रे कार्यं रोचते। बालकाय कथा रोचते। व्याकरणं कस्मै रोचते? व्याकरणं जनार्दनाय रोचते। पठनं कस्यै रोचते? लतायै पठनं रोचते उत्तमम्। आभरणं कस्यै रोचते? आभरणं वाण्यै रोचते उत्तमम्। कार्यं कस्मै रोचते? कार्यं पित्रे रोचते कथा कस्मै रोचते? कथा बालकाय रोचते। क्रीडा कस्मै रोचते? क्रीडा अरविन्दाय रोचते। नृत्यं कस्यै रोचते? नृत्यं भगिन्यै रोचते इदानीं चतुर्थी विभक्त्यन्तपदं बहुवचने भवति। तादृशवाक्यानि कानिचन वदामि। शिशुभ्यः क्षीरं रोचते। बालकेभ्यः क्रीडा रोचते। तरुणेभ्यः कलहः न रोचते। वृद्धेभ्यः मधुरं न रोचते। महिलाभ्यः शाटिका रोचते। महिलाभ्यः कलहः रोचते। महिलाभ्यः कलहः रोचते। रोचते वा? न महिलाभ्यः कलहः न रोचते। सत्यं सत्यं महिलाभ्यः कलहः न रोचते। रोचते प्रयोगे चतुर्थी विभक्ति बहुवचन रूपाणि उपयुज्य वाक्यानि उक्तवन्तः। इदानीं कोष्टकस्य साहाय्येन इतोपि अधिकानि वाक्यानि वदामः। रोचते इति क्रियापदमस्ति, अतः चतुर्थी विभक्तिः एतेषां भवति इति जानीमः। तर्हि वाक्यं कथं भवति? बालकाः इत्यत्र चतुर्थी विभक्तिः। बालकेभ्यः भ्रमणं रोचते। पुनः वदन्तु। बालकेभ्यः भ्रमणं रोचते। शिक्षकेभ्यः पाठनं रोचते। पंडितेभ्यः रामायणं रोचते। सज्जनेभ्यः कार्यं
पाठनं केभ्यः रोचते? पाठनं शिक्षकेभ्यः रोचते। उत्तमं। कार्यं केभ्यः रोचते? कार्यं सज्जनेभ्यः रोचते। युद्धं केभ्यः रोचते? युद्धं सैनिकेभ्यः रोचते। कार्यं काभ्यः रोचते? कार्यं मातृभ्यः रोचते। इदानीम् एतादृशानि वाक्यानि भवन्तः एव चिन्तयित्वा वदन्तु। छात्रेभ्यः परीक्षा रोचते। उत्तमम्। बालकेभ्यः कार्यं न रोचते। तरुणेभ्यः चलचित्राणि रोचन्ते। शिक्षकेभ्यः उत्तमछात्राः रोचन्ते। वाहनचालकेभ्यः सम्मर्दः न रोचन्ते। पुनः वदतु। वाहनचालकेभ्यः सम्मर्दः न रोचते। मातृभ्यः शिशुः न रोचते। मातृभ्यः शिशुः। पुनः वदतु। मातृभ्यः शिशुः रोचते। अब आप जान गए होंगे कि रोचते के साथ चतुर्थी बहुवचन रूपों का प्रयोग कैसे होता है। इदानीं वयम् एकं सुभाषितं शृणुमः। केयूरान विभूषयन्ति पुरुषम् हारान चन्द्रोज्ज्वलाः केयूरान विभूषयन्ति पुरुषम् हारान चन्द्रोज्ज्वलाः न स्नानं न विलेपनं न कुसुमं नालङ्कृता मूर्धजाः वाण्येका समलङ्करोति पुरुषं या संस्कृता धार्यते क्षीयन्ते खलु भूषणानि सततं वाग्भूषणं भूषणं वाग्भूषणं भूषणं वाग्भूषणं भूषणं वाग्भूषणं भूषणम् केयूरान विभूषयन्ति पुरुषम् हारान चन्द्रोज्ज्वलाः केयूरान विभूषयन्ति पुरुषम् हारान चन्द्रोज्ज्वलाः न स्नानं न विलेपनं न कुसुमं नालङ्कृता मूर्धजाः वाण्येका समलङ्करोति पुरुषं या संस्कृता धार्यते क्षीयन्ते खलु भूषणानि सततं वाग्भूषणं भूषणं वाग्भूषणं भूषणं वाग्भूषणं भूषणम्। श्रुतस्य सुभाषितस्य अर्थः एवमस्ति। एतस्मिन् सुभाषिते वाण्याः महत्त्वं वर्णितमस्ति। मनुष्यः स्नानं करोति, स्नानानन्तरं विलेपनं करोति, विलेपनानन्तरं कुसुमानि धरति, सुन्दरवस्त्राणि धरति, केशप्रसाधनं करोति, आभरणानि धरति, परन्तु एतानि सर्वाणि अपि अत्यन्तं क्षणिकानि। एतत् सर्वं किमर्थं करोति? स्वस्य सौन्दर्यं वर्धतामिति। परन्तु निश्चयेन एतैः स्वसौन्दर्यं वर्धते वा? नैव। एतानि सर्वाणि अपि अत्यन्तं क्षणिकानि। तर्हि शाश्वतं सौन्दर्यदायकं किमस्ति? संस्कृता वाणी एव मनुष्यं समलङ्करोति। वाग्भूषणं सततं भूषणम् इति सुभाषिते बहु सुन्दरतया वर्णितमस्ति। सुभाषित का अर्थ: अनेक आभूषण धरने से ही मनुष्य की शोभा नहीं बढ़ती। चंद्र जैसे सुंदर हार,
सुगंधित द्रव्यों का लेपन, सुगंधित जल से स्नान, अच्छी तरह से संवारे हुए बाल, फूलों का श्रृंगार, ये सब शरीर को सजाने वाले तत्व हैं जो शाश्वत नहीं है। सुसंस्कृत मीठी वाणी मनुष्य के जीवन को संवारती है, इसलिए सुसंस्कृत वाणी ही मनुष्य का वास्तविक श्रृंगार है, यही शाश्वत तत्व है। कस्मिंश्चित् ग्रामे सुकन्या नाम एका महिला वसति स्म। सा शस्त्रविद्यायां बहु नैपुण्यं सम्पादितवती आसीत्। प्रतिदिनं राजपुत्रान् पाठयति स्म शस्त्रविद्यां। राज्ञः गुरुः अपि सा एव आसीत्। प्रतिदिनं बहु वेतनं प्राप्नोति स्म, अतः तस्याः गृहं बहु वैभवपूर्णमेव आसीत्। परन्तु सा तु अत्यन्तं सरला आसीत्, विरक्तजीवनं करोति स्म। एकस्मिन् दिने केशवः नाम कश्चन युवकः महिलायाः समीपे आगतवान्। सः प्रार्थितवान्, अहं दरिद्रः, तथापि मम शस्त्रविद्यायाम् आसक्तिः अस्ति, कृपया भवती मां शस्त्रविद्यां पाठयति वा इति सः पृष्टवान्। सा सुकन्या माता अङ्गीकृतवती। अत्यन्तं श्रद्धया युवकं पाठितवती। पाठनानन्तरं सः शिष्यः अपि शस्त्रविद्यायां पारङ्गतः जातः। गमनसमये माता तम् उक्तवती, भोः भवान् तु इदानीं पारङ्गतः अस्ति, इतः परं भवान् स्वजीवनं कुत्रापि निर्वहतु, परन्तु जीवने एकं पाठं न विस्मरतु, कदापि गर्वेण व्यवहारं न करोतु। सः अङ्गीकृत्य गतवान्। परन्तु केशवः केवलं शस्त्रविद्यां सम्पादयितुम् आगतवान्। सः कदापि सुकन्यामातरं श्रद्धया न दृष्टवान्। इतः निर्गतः सः राज्ञः अङ्गरक्षकदले सैनिकपदवीं प्राप्तवान्। तत्रापि सः अत्यन्तं गर्वेण व्यवहृतवान्। सर्वदा अहं खड्गविद्यायाम् अत्यन्तं श्रेष्ठः इति मदपूर्वकं व्यवहरति स्म। अन्ये सर्वे वदन्ति स्म, एतावान् अहङ्कारः मास्तु, भवान् मातुः वचनं स्मरतु, कदापि गर्वेण व्यवहारः न करणीयः इति तं स्मारयन्ति स्म। तथापि सः तां मातरमेव निन्दति स्म। सः वदति स्म, सा तु वृद्धा, तस्याः दण्डमपि उन्नेतुं शक्तिः नास्ति, मम पुरतः सा क्व, एवम् अहङ्कारपूर्वकं सः वदति स्म। कथञ्चित् कर्णाकर्णिकतया सा वृद्धा एतद्वचनं श्रुतवती। सापि राजास्थानम् आगतवती। तस्य पुरतः स्थितवती। शाटिकायाः अन्तः हस्तः आसीत्। भोः, गर्वप्रदर्शनमात्रेण किमपि साधितं न भवति, भवतः युद्धपरिणतिं प्रदर्शयतु इति। सः अपि एतां निन्दन् योद्धुम् आरब्धवान्। जनाः मास्तु मास्तु, गुरुणा सह युद्धं मास्तु इति उक्तवन्तः, तथापि सः स्वयम् आक्रमणं कृतवान्। सावधानेन पश्यन्ती वृद्धा माता स्वशाटिकातः रजतवर्णां दर्वीं बहिः निष्कास्य तस्य शिरसि कुट्टितवती, तस्य खड्गञ्च पातितवती। आश्चर्यचकितः केशवः दिङ्मूढः जातः। स्वपराजयं सः अङ्गीकृतवान्, तां नतवाञ्च। आगत्य, भोः मम अहङ्कारं क्षाम्यतु इति प्रार्थितवान्। सा मातापि, भोः शिष्य, भवान् इदानीं परिवर्तितः अस्ति, भवन्तम् अहं सम्यक् शस्त्रविद्यां पाठयामि, माम् अनुसरतु इति उक्तवती। सः अपि ताम् अनुसृत्य गतवान्। बहुकालं पुनः शस्त्राभ्यासं ज्ञातवान्। अनन्तरं सः निपुणः जातः निश्चयेन। सा माता अपि वृद्धा जाता, शय्यां गृहीतवती। तस्मिन् समये एकम् अमृतवचनम् उक्तवती, भोः केशव, जीवने कदापि अहङ्कार व्यवहारं न करोतु, सर्वदा विनयपूर्वकं व्यवहरतु इति आदिष्टवती। केशवः अपि कदापि अनन्तरं स्वजीवने अहङ्कारं न प्रदर्शितवान्, अत्यन्तं विनयपूर्वकं जीवितवान्। कथायाः अर्थं ज्ञातवन्तः किल? धन्यवादः। नमो नमः। इसी के साथ अब यह पाठ समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए धन्यवाद।